శ్రీ అండి షిప్లోంచి సూర్యాస్తమయం ఎంత అందంగా ఉందో కదండి ఆ సూర్య భగవానుడు ఎంత అందంగా కనబడుతున్నాడో సముద్రంలో చూసారా అండి ఆ సూర్యకిరణాలు ఎంత అందం అందంగా కనబడుతున్నాయో ఇది బహమస్ దగ్గర అనమాట అంటే బర్మిడల్ ట్రయాంగిల్ దగ్గరే అనమాట ఎంత అందంగా ఉందో ఇక్కడ సూర్యాస్తమయం అంటే మన భారతదేశంలో సూర్యోదయం సమయం అన్నమాట ఆదిత్యహృదయం తో యుద్ధ పరిశ్రాంతం సమరే స్థితం రావణం జాగ్రత్త యుద్ధాయ సముపస్థితం दैवतैश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु सनातनं येन सर्वानरेमत्सा समरे वि जयेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रनाशनं चिन्ताशोकप्रशमनम् आयुर्वर्दनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वा विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोह्येषा तेजस्वी रश्मिपावनः एष देवासुरगणान् लोकान् पातिकभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोदनदः कालो यमः सोमा यां पतिः पितरो वसवः साध्या यश्विनौ मरुतो मनुः प्रभाकरः आदित्यः सविता सूर्यः कगः पूषाः कबस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेतादिबाकरः हरिदस्वसहस्राचि सप्तसप्तेर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा माताण्ड अंशुमान् हिरण्यकर्पशिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्कशिशिरनाशनः यो मनातस्तमो भेदे रुग्याजुस्सामपारगः घनावृष्टिरपामित्रः विन्ध्यावीथिप्लवङ्गमः अत मृत्युः पिङ्गलस्सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वा भवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्कणानां पतये दिनाधिपतये नमः जयाय जयभत्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मात्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्या वचसे भास्मते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतज्ञाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराफाय वह्नये विश्वकर्मणे नमस्तमोऽभिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपस्त्येषा वर्षत्येषा खपस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतुवैश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः येनमापत्सुकृत्येषु कान्तारेषु भयेषु च कीर्तयन्पुरुषः कश्चिन्नाावशीदति राघव पूजयस्वेनमेकाग्रः देवा देवजगत्पतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वम् वधिष्यसि एवमुक्त्वा तदागस्त्यो जगामाच च एतच्छ्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यप्रेक्षजत्वा तु परं हर्षामवाप्तवान् शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्यसृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे यस्याधृतिधृतोऽभवत् अथा रविरवदन्निरीक्ष्य रामं मुथितमनाः परमं प्रहृष्यमाणः निशिचरपते संशयं विदित्वा सुरगणमत्यगतो वचस्त्वरेति इत्याश्ये श्रीमद् रामायणे वाल्मीकये आदिकाव्ये युक्तकाण्डे पञ्चाधिकशततमः सर्गः जपाकुसुमं सङ्काशं काश्यपेयमहात्युतिं तमोरिं सर्वपापग्नम् प्रणतोऽस्मि दिवाकरम् असतो मा सत्कमया तमसोमा मृत्योर्मा मृत्योर्म अमृतङ्गमय शान्ति शान्ते हे